हरिः ॐ श्रीमन्नारायणीयमु दब्बदि आरोदयशकमु उद्धवनि दौत्यमु गत्वा सांदीपनि मद चतुष्यष्टि मात्रैरहोभिः सर्वज्ञस्वं सहमुसलिना सर्वविद्यागृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यं स्मृत्वा स्मृत्वा पशुपशुदृशः प्रेमभारप्रणुन्ना कारुण्येन त्वमपि विवसः प्राहिणोरुद्धवन्तं किं चामुष्मै परमसुहृदे भक्तवर्यायतासाम् भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्य प्रथिमपि कोकुलं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहु स रमयामास यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरम् त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिधामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथ पायाः आश्लेषाणामृतवपुषो हन्त चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितलितम् विश्लथत्केसपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवसवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् शोधविज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयिभिर्वधूभिः तत्तद्वार्ता स रसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथः सैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुपृतयस्त्वन्मयं सर्वमेवम् दृष्ट्वा तत्रव्यमुहदधिकं विस्मयादुद्धवोऽयं राधाया मे प्रियतममिदं मत्प्रियैवम् ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रिये वा इत्याद्येवा प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थं वादैररमयदमदयम् इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीं येष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो सङ्गमो वा वियोगः तुल्यो वः स्यादिति तव गिरास्था एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपि नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवन्तं दृष्ट्वा हृष्टो गुरुपुरपते దౌత్యము అను డబ్ ఆరో దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద డబ్బది ఏడవ దశకము జరాసంధాదులతో యుద్ధము ముచుకుందని అనుగ్రహించుట सैरन्ध्र्यास्तदनुचिरं स्मरातुराया यातो भूस् सुललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्याः प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्र पयोधरां विविधमाननमादधति मुदा रहसितां रमयां च कृशे सुखं पृष्टावरं पुनरसाववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुध्यमस्त्विति वदेद्बुध एव कामं सामीप्यमस्त्वनिसमित्यपि नाब्रवीत् किं ततो भवान् देव निसासु कासुचिन्मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वत तन्त्रविद्बभौ अक्रूरमन्दिरमितो अभ्यचितो बहुनुतो मुदितेन तेन एवं विसृज्य विपिनागत पाण्डवेयवृत्तं विवेदित तथा धृतराष्ट्र चेष्टां विखाता जामातु परमसुहृदो भोजनृपते जरासंधेरुन्धत्य नवधिरुषां धेदमधुरां जरासंधेरुन्धत्य नवधिरुषां धेदमधुरां बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समकृथाः बद्धं बलादथेन बलोत्तरं त्वं भूयोचितैनं बलो निःशेषदिग्जय समाहृत विश्वसैन्यात् कोण्यस्ततो हि बलपौरुषवांस्तदानीं भग्नस लग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यधित षोडशकृत्व एवम् अक्षौहिणी शिव शिवास्य जघन्थ विष्णो सम्भूय सैकनवति त्रिशतं तदानीम् समरे समुपेयुषित्वं दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या स्पष्ट्राभिधाप्य पुरमासु पयोधि मध्ये तत्राथयोगबलतः स्वजनाननैषीः पद्भ्यां त्वं पद्ममालीचकित इव पुरा निर्गतो धावमानो पद्भ्यां त्वं पद्ममालीचकित इव पुरा निर्गतो धावमानो म्लेच्छे सेनानुयातो वध सुकृतविहीनेन शैले न्यलेशीः सुप्तेनाङ्ग्रा सुप्तेनाङ्ग्र्या द्रुतमथमुचुकुन्देन भस्मीकृतेऽस्मिन् भोपायास्मै गुहान्ते सुललितवपुषा तस्थिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे देवेति स्तुवन्तं वरविततिषु तं निःस्पृहं वीक्ष्य हृष्यन् मुक्ते स्थूल्यां च भक्तिं धृतसकलमलां मोक्षमप्यासु दत्वा कार्यं हिंसाभिशुध्यै तप इति च तदा प्रार्थलोकप्रतीत्यै तदनु मधुरां गत्वा हत्वा च मुं जवनाहृतां मगधपतिना मार्गे సైన్యై పురేవ నివారిత చరమ విజయం దర్పాయాస్మై ప్రదాయ పలాయితో సైన్య పురే నివారి చర్పాయాధాదులతో యుద్ధము మూచుకుందని అనుగ్రహించుటాను డబ్బది ఏడో దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవిందారాయణ నారాయణ గోవింద लक्ष्मी नारायण नारायण गोविन्द डब्बदि एन्मोदौ दशकमु रुक्मिणी रुक्मिणीसन्देशमु त्रिदश वर्धकि वर्धितकौशलं त्रिदश दत्त समस्तविभूतिमत् जलधिमध्यगतं त्वम भूषयो नवपुरं वपुरं चित्रोचिषा ददुषिरेवत भूभृतिरेवतीं हलभृते तनयां विधिशासनात् महितमुत्सवघोषमपुपुषः समुदितैर्मुदितैः सह यादवैः अध विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि सहोदरः स्वयमदित्सत चेदिमहीभुजे स्वतमसा तमसाधुमुपाश्रयन् चिरद्धृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितं द्विजसुतोऽपि च तूर्णमुपाययौ तव पुरं हि मुदमवाप च सादरपूजितः स भवता भवतापहृता स्वयं स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी यि समुत्सुकया निजधीरतारहितया हितया, हितया प्रहितोऽस्म्यहम् तव हृतास्मि पुरैव गुणैरहं हरति मां किल चेदिनृपोऽधुना अयि कृपालय पालय मामिति प्रजगदे जगदेकपते तया असरणं यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरा सुतनो रतनोद्भृशं सुहृदयं हृदयं तव कातरम् अकथयस्त्वमथै न मये सखे तदधिका मम मन्मथ वेदना नृपसमक्षमुपेत्यहराम्यहं ददयितां दयितामसिते क्षणां प्रमुदितेन च तेन समं तदा ఖిలా పదం శ్రీకృష్ణుకు రుక్మిణి సందేశము అను డెబ్బి ఎనభదవ దశకం సమాప్తము నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ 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 గోవింద लक्ष्मीनारायण नारायण गोविन्द डब्बदि तमिदकमु रुक्मिणी स्वयंवरमु बलसमेत बलानुगतो भवान् पुरमगाहत भीष्मकमानितः द्विजसुतं त्वदुपागमवादिनं धृतरसा तरसा प्रणनाम भुवनकान्तमवेक्ष्य भवद्वपुनृपसुतस्य चेष्टितम् विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निषा तदनुवन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरम् मुहुरया च तत्पदपङ्कजे निपतिता पतितां तव केवलं समवलोक्य कुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरञ्जित दिङ्मुखा भुवनमोहनरूपरुच तदा त्वमपि देवकटाक्षविमोक्षणैः प्रमदया मदयां च कृशे मनाक् त्वनुगमिष्यसि चन्द्रमुखीति तां सरसमेत्यकरेण हरन् क्षणात् समधिरोप्य रथं त्वमापाहृथा भुवि ततो विततो निनदो द्विषाम् क्वनुगतः पशुपालयिति क्रुधा कृतरणायदुभिश्च दिता नृपाः न तु भवानुदचाल्यततैरहो पिशुनकैः सुनकैरिव केसरी तदनुरुक्मिणमागतमाहवे वधमुपेक्ष्य निबध्य विरूपयन् कृतमदं परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसां प्रणय कौतुकजृम्भितमन्मथालु नाथ यथा सुखं रहसितां हसितां सुलसन्मुखीं प्रमदमाकलयन् पुनरेकदा ऋजुमतेः किल भवान् వరతనోరతనోదతి తదీకైరాల కౌసలై ప్రణయి అధిగం సుఖయన్మాం అయి ముకుందవచ్చరి ప్రగదతాం గదతరు రుక్మిణీ స్వయం వరమోను డబ్బతి తొమ్మిదవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द्यमन्त कोपाख्यानमुत्रामदर्कलब्धं दिव्यं शमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं भाति नूनं तस्यात्मजां त्वयिरतां चलतो विवोढुम् अदत्तु अदत्तं तं तं तुमनसा प्रसेन भ्राता गलभुविहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय दधिवान् गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिगुहां भवन्तमपि तर्कयन् स्वयं जाम्बवान् मुकुन्दशरणं हिमां कैह रोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं बुद्ध्वाधते बुद्ध्वाधतेन दत्तां नव बुद्ध्वाधतेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनिगृह्णन् सपदि च सत्राजिते मणिं प्रादाः तदनुस खलु व्रीडालोलो विलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यै वादान्मणिं गहनाशयः व्रीडाकुलां रमयति त्वयि सत्यभामां। मां कौन्तेयदाः कथयाथ कुरून् प्रयाते हि गान्धिनेयकृतवर्म गिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरुनुपगतामवलोक्य कान्ताम् हत्वा द्रुतं शतधनुं समहर्षयस्ताम् रत्ने स शङ्क इव मैथिलगेहमेत्य रामो गदां समसि शिक्षत धार्तराष्ट्रम् अक्रोर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोजहिंसाम् अक्रूरतो मणिमना कृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव का कथमतिः कथमी स जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव भयेन कृतवर्मयुतं पुनस्तम् आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्तरसयः पवने सपायाः स्यन्तकोपाख्यानमो अनु एयो दशकं समाप्तम् नारायण ना, नारायण ना गोविन्द श्रीमन्नारायण नारायण ना, नारा ना गोविन्द ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓ